नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। नमस्कार मारा, आज मारा पर बह रुद्र मंत्र यम जन सारी कशर बट यूज़ करान हर शिव पूजाय मंज बे शिवरात्रि पे यूज़ करान नहीं करान। यह मारा यवान यजुर्वेदिक 18 अध्याय मंज। तो बह अगर तुह यह पसंद ओव तेल कर बह यह वार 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 सोरे रुद्र मंत्र अपलोड। अगर तुह यह कोर्व तुह ओव यह पसंद तो बह कर तेल यह वार वार अपलोड, नत तुह पन्नी जाए तो बह पन्नी जाए। मैं मारा आए ओतर 10वीं मज गयस पास, मैं आए इंग्लिशस मज 10 out of 10, मगर तमुक मतलब गो न बह हेक न हिंदी पट कह वनित या संस्कृत हेक न। असंख्यात सहस्राणि रुद्र आदि भूमयां तेषां सहस्रयोजने वदन्वाने तन्मसे अस्मिन् महर्तन्वे अन्तरिक्षे भवादि तेषां सहस्रयोजने वदन्वाने तन्मसि नीलग्रीवाशितिकण्ठादिवं रुद्र उपाश्रिता तेषां सहस्रयोजने वदन्वाने तन्मसि नीलग्रीवाशितिकण्ठा शर्वादाख्यामाचरा तेषां सहस्रयोजने धन्वाने तन्मसि ये वृक्षेषु शेषि पञ्जरा नीलग्रीवा विलोहिता तेषां सहस्रयोजने धन्वाने तन्मसि ये पथां पथि रक्षएलावृदायुर्युधा तेषां सहस्रयोजने धन्वाने तन्मसि ये भूतानामधिपतयो विशिखा कपर्दिना तेषां सहस्रयोजने धन्वाने तन्मसि ये तीर्थानि प्रचरन्ति स्रकहस्तनिषङ्गिना तेषां सहस्रयोजने धन्वाने तन्मसि ये अनेषु विविद्यन्ति पात्रेषु पिबतो जनान् तेषां सहस्रयोजने धन्वाने तन्मसि ये तावन्तश्च भूयाश्च दिशो रुद्रवितस्थरे तेषां सहस्रयोजने धन्वाने तन्मसि नमस्तु रुद्रेभ्यो ये दिवि येषां वर्षमीशवा तेभ्यो दश प्राची दश दक्षिणा दश प्रतीची दश उदीची दशोर्धवा तेभ्यो नमस्तु ते नो वन्तु ते नो मृडयन्तु ते यं दोष्मीयश्च नो दोष्टि तमेषां जम्बे ददमः। नमस्तु रुद्रेभ्यो ये अन्तरिक्षे येषां वात ईशवा तेभ्यो दश प्राची दश दक्षिणा दश प्रतीची दश उदीची दशोर्धवा तेभ्यो नमस्तु ते नो वन्तु ते नो मृडयन्तु ते यं दोष्मीयश्च नो दोष्टि तमेषां जम्बे ददमः। नमस्तु रुद्रेभ्यो ये पृथिव्यां येषामन्नमीशवा तेभ्यो दश प्राची दश दक्षिणा दश प्रतीची दश दशोर्धवा तेभ्यो नमस्तु ते नो वन्तु ते न मृडयन्तु ते यं दोष्मीयश्च नो दोष्टि तमेषां जम्बे ददमः। ॐ यो रुद्रो अग्नो य अप्सु यो औषधिषु य वनस्पतिषु ॐ रुद्रो विश्वभुवना विवेश तस्मै रुद्राय नमस्तु देवा। महादेवा शर्वदेवा रुद्रदेवा पशुपतिदेवा उग्रदेवा महादेवा भीमदेवा ईशानदेवा शत्रुदेश्वर मृत्युंजय भटारका पार्वती सहिता परमेश्वरा प्रियतां प्रियतस्तो।